अचिन्त्या व्यक्त रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् ब्रह्मा तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। गुरुचरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। ओम श्री राम जय राम जय जय राम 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 श्री राम जय राम जय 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 राम राम श्री श्री राम राम जय जय राम राम जय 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 राम राम श्री श्री राम राम जय जय राम राम जय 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 राम राम श्री श्री राम राम जय जय राम राम जय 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 राम राम श्री राम जय राम जय जय राम श्री श्री राम राम जय जय राम राम जय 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 राम राम श्री राम जय राम जय जय राम श्री राम जय राम राम जय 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 राम श्री राम जय राम राम जय जय राम श्री राम श्री जय राम जय राम राम जय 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 राम राम श्री राम जय राम जय जय राम श्री राम जय राम जय जय राम। हरि ओम सर्वेभ्यो सर्वेभ्यो नमः। अयि भो मित्राणि, अद्य वयम् उपस्थिताः सूर्यसिद्धान्तस्य स्पष्टाधिकारे कथं भूपरिधि ज्ञानम् अस्ति, भूपरिधि ज्ञानं कृत्वा अभीष्ट परिधेः ज्ञानं कथं भवेत् तत्सम्बन्धी ज्ञानाय वयम् उपस्थिताः अत्र एकवारं पश्यन्तु। उपस्थापयामि। वयं जानीमः यत् सूर्य सिद्धान्तस्य स्पष्टाधिकारे ग्रहाणां स्पष्टीकरण प्रक्रिया अस्माभिः अनुपाल्यते। स्पष्टीकरण प्रक्रियायां कथं संस्काराः क्रियन्ते, संस्काराणां क्रमः कथं भवति तत्सम्बन्धित विज्ञानम् अत्र उपस्थापितं। यतो हि संस्काराणां विना जनः ग्रहाश्च ग्रहाः न भवन्ति, जनः न भवन्ति, मनुष्यः न भवति। तर्हि ये देवाः सन्ति, देवाः अपि देवाः न सन्ति। ग्रहारूपेण ये देवाः वर्तन्ते ते संस्कारं विना ते देवाः न वर्तन्ते। यदा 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 इन्द्रः, देवराज इन्द्रः तथा कार्यं कुर्वन्ति यथा मा करणीयं, तदा तदा तस्य अहङ्कारस्य रोटनाय भगवता वा अन्येषां सामान्यजनानां माध्यमेन इन्द्रस्य अपि अहङ्कारस्य त्रुटि जाता। अतः तत्र कथं संस्काराः क्रियन्ते ग्रहाणाम्, अत्र सर्वादौ ग्रहाणां संस्कारेषु तर्हि ग्रहाणां गति द्विधा भवति मुख्यतया। वस्तुतः अष्टधा गतिः भवन्ति, तेषाम् अष्टधा गतिः नाम तर्हि भागद्वयं क्रियते। तर्हि प्रागतित्वं ग्रहाणां प्रथमा भवति प्रागतित्वम्, अपरश्च भवति दक्षिणोत्तरागति। दक्षिणोत्तरागति नाम यदि ग्रह दक्षिणोत्तरे गच्छति चेत्, कुतः दक्षिणोत्तरे ग्रह कुत्र गच्छति,
दक्षिणोत्तरे गच्छति। कुतः? नाड़ीवृत्तात्, नाड़ीवृत्तात्, क्रांतिवृत्तात् वा, क्रांतिवृत्तात् ग्रहः, क्रांतिवृत्तात् ग्रहः दक्षिणे उत्तरे वा भवति। वस्तुतः नाड़ीवृत्तात् क्रांतिवृत्तं दक्षिणोत्तरे भवति चेत्, नाड़ीवृत्तात् क्रांतिवृत्तं दक्षिणोत्तरे भवति चेत् तदा क्रांति भवति। परन्तु यदि यदि क्रांतिवृत्त ग्रह विमंडल अनयोः अंतरं भवति चेत् तदा दक्षिणोत्तरान्तरं भवति, तत्र भवति विक्षेपः। अत्र पश्यन्तु मित्राणि, अत्र क्रांतिवृत्तम् अत्र अस्माभिः अनुमीतं। क्रांतिवृत्तम् अत्र भवति विमण्डलं, क्रांतिवृत्तम् अत्र बहूनि बहूनि बहवः रेखाः अत्र भवन्ति। बहवः रेखा नाम कुत्रचित् चन्द्रविमण्डलं, कुत्रचित् भवति होमविमण्डलं, बुधविमण्डलं, जीवः विमण्डलं, शनिविमण्डलम्। एवमेव प्रकारेण सर्वेषां ग्रहाणां कक्षा, अत्र अष्टाः कक्षाः, षड् ग्रहाणां कक्षा। यतोहि राहु केत्वश्च कक्षा विशेषेण न भवति। यत्र सूर्ये भ्रमति, यत्र चन्द्रः भ्रमति, अनयोः मेलनं यत्र भवति पूर्वस्यां दिशि पश्चिमायां दिशि, अनयोः वृत्तयोः मेलनं, न तु ग्रहाणां। ग्रहयोः मेलनं तत्र नास्ति। सूर्यस्य मेलनं, सूर्यवृत्तस्य मेलनं नाम सूर्यविमण्डलस्य मेलनं, येन सह सूर्यवृत्तस्य, क्रान्तिवृत्तेन सह। क्रान्तिवृत्तं नाम यस्मिन् वृत्ते भ्रमति सूर्यः, सूर्य यस्मिन् वृत्ते भ्रमति तस्य नाम क्रांतिवृत्तम्। चन्द्रः यस्मिन् वृत्ते भ्रमति तस्य नाम भवति विमण्डलं, चन्द्रविमण्डलम्। चन्द्रविमण्डलं क्रांतिवृत्तम् अनयोः पूर्वे पश्चिमे च सम्पातौ भवतः। ततः पूर्वे यः सम्पातः तस्य नाम भवति राहु, पश्चिमे यः सम्पातः भवति तस्य नाम भवति केतुरिति संज्ञा। तर्हि कयोः मेलनं राहु, तत्र कदाचित् प्रश्नः समुदेति चेत् तदा तस्य समाधानम् अस्ति। पूर्वस्यां दिशि पूर्वस्यां दिशि क्रांतिवृत्त चन्द्रविमण्डलयोः पूर्वी सम्पात नाम भवति राहु। तर्हि तद्वत् क्रांतिवृत्तस्य चन्द्रविमण्डलस्य पश्चिमी यः पातः मेलनं स्थानं भवति तस्य संज्ञा भवति केतु। अत्र पश्यन्तु, अत्र दर्शनेन किं ज्ञायते? अत्र दर्शनेन ज्ञायते अत्रैव मेलनं जातं, सम्पातस्थाने एव मेलनं जातं। यदि भवतः सम्मुखे पूर्वस्यां दिशि यत् मेलनं वर्तते, सम्पातः वर्तते, तस्यैव दर्शनं भवद्भिः क्रियते। परन्तु पश्चिमायां यद् मेलनम् अस्ति तस्य दर्शनं कदापि भवितुं न अर्हति। अतः तस्य ज्ञानाय यदा पातस्पष्टः क्रियते, पातस्पष्टः नाम पूर्वी सम्पातः, तदा तत्र षड्राशि योजनेन अत्र पश्यन्तु, अत्र चन्द्रविमण्डलं क्रांतिवृत्त अनयोः मध्ये अन्तरमपि अस्ति। तर्हि अत्र मेलनम्, अत्रापि मेलनम्, अत्र मेलनम्, अत्र मेलनम्, अत्र राहु, अत्र केतुरिति संज्ञा। परंतु दर्शनेन किं ज्ञायते? एकः एव सम्पातः। पर ऐसा नहीं है भाई, दो जगह मिलते हैं, भले ही दिखे एक ही जगह मिले हैं, समझे? दो दिल मिल रहे हैं मगर चुपके चुपके, सबको ये है, अब सबको ये है खबर है मगर चुपके चुपके। अस्तु, अत्र क्रांतिवृत्त चन्द्रविमण्डल अनयोः पूर्वी सम्पातः यः भवति तस्यैव संज्ञा भवति राहु। क्रांतिवृत्त चन्द्रविमण्डल अनयोः पश्चिमी यः सम्पातः भवति तस्य संज्ञा भवति केतुरिति। अनयोः पातकारणेन एव प्रभावः। अरे भैया, दोनों ने फील्डिंग लगा ली, इधर राहु ने इधर केतु ने। दोनों ने कहा कि जब तुम्हारे एरिया में आएगा तो तुम खेल लेना, तुम खींच लेना, क्योंकि पाते कहा, पाते प्रभावः, पात में चुंबकत्व है। कैसा चुंबकत्व? अब मैं आपको ले चलता हूं वहां जहां भारत का सबसे समृद्ध राज्य माना जाता है, माननीय प्रधानमंत्री जी का राज्य गुजरात प्रांते, तत्र सोमनाथ मंदिरम् अस्माभिः श्रुतम्। तत्र मुगलकानां तत्र
आक्रमणं यदा जातं तत्र स्वर्णमयी मूर्ति नाम स्वर्णमयी मूर्ति ये वर्तन्ते। स्वर्णमयी मूर्ति नाम चोदित्वा तत्र ते गच्छन्ति। तर्हि तत्र किं स्यात्, तत्र विशेषः भवति, तत्र एका विशिष्टा मूर्ति मध्ये स्यात्, एका विशेषा मूर्ति तत्र स्यात्, यत्र आधाररहिता निबद्धा, निबद्ध मूर्ति आधाररहित यथा एतद् वर्तते, एतद् वर्तते, परन्तु एतस्य आधारः मम अंगुष्ठ रिपुदमन जी, अस्तु। तर्हि तत्र किं स्यात्, रिपुदमन जी रोक क्यों जी दिया, गुरुदेव। जी रोक गुरुदेव। क्यों दिया? नहीं वो अपने आप कट गया था सिग्नल की वजह से अभी। अस्तु। जी। तत्र गुजरात प्रान्ते सोमनाथ मन्दिरे तत्र आधाररहिता निबद्धाः, निबद्धा नाम बन्धेन रहिताः, बंधेन रहित। निर्गताः बन्धनं यस्मात्, यस्मात् बंधनम नास्ति। अरे भैया बंधन नहीं है उसमें, बीच में ऐसे खड़ी है, ऐसे खड़ी है। दक्षिणोत्तरे अपि किमपि नास्ति, ऊर्ध्व अधः किमपि नास्ति, सदा सः मुगलः चिन्तयन्ति अत्र तु कश्चन विशेषः अस्ति, विशेषप्रभावः। तर्हि तर्हि एनं नीत्वम् इच्छा अस्ति, परन्तु कथं नेतव्यं, तदा सः चिन्तयन्ति। तदा सः वणिजा ये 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 तत्र तेषां मन्दिरस्य ये पुजारिणः वर्तन्ते तेषां पार्श्वे सः गच्छति, पृच्छति कथम् एनं नेतुं शक्यते, तस्य समाधानं ददातु। सः वदति अहं तु आर्किटेक्ट् नास्मि, अहम् इंजीनियर नास्मि, अतः इंजीनियर अन्यः, आर्किटेक्ट् अन्यः, तदा मया न निर्मितम् एतद्, एनं मया न निर्मितं, तदा कथं मया वक्तुं शक्यते, अतः मम पार्श्वे एतस्य ज्ञानं नास्ति। तदा तस्य कंठे कंठे धारधारयन्त्रं स्थापयति। तर्हि यदि भवान् न वदति चेत् तदा केषां पार्श्वे एतस्य ज्ञानं, तदा भवतः गर्दनस्य त्रोटनं करोमि, आपकी गर्दन उड़ा दी जाएगी। तो चुपचाप बोल दो कि क्या कारण है, कि किसके पास इसका ज्ञान है। सः वदति आर्किटेक्ट् पार्श्वे एतस्य ज्ञानं भवितुम् अर्हति। तदा सः तेषां पार्श्वे गच्छति, पृच्छति अत्र प्रभावरहितः अत्र मूर्ति दृश्यते, कुत्रचित् बन्धनमपि न दृश्यते, अत्र का विशेषता। सः वारं वारं वदति अत्र विशेषता अस्ति, भगवत्कृपया एव एषः सम्भवति, अन्यथा न भवति। परन्तु अस्माकं चक्षुभ्यां यत्किमपि दृश्यते तत्र तत्र किमपि चमत्कारः नास्ति। अरे ये तो टेक्निक है भाई, जो जितना अच्छा टेक्निक लगा लेगा उतना अच्छा वैज्ञानिक। अत्र आगत्य अल्बर्ट आइंस्टीन महोदयेन सहस्राधिक पैटर्न कृतं। तत्र यतोहि भौतिकं यत्किमपि अस्ति तत्र यदि तेषां दृष्टिः अस्ति चेत् तदा तस्य समाधानं प्राप्यते एव। तदा सः पृच्छति तर्हि एतस्य रहस्यं प्रतिपादयतु। सः रहस्यं वदति अत्र किमपि विशेषेण नास्ति, अत्र चुम्बकः मया स्थापितः, अत्र लोहः मया स्थापितः, मध्ये किमपि विशेषः, मध्ये किमपि मूर्ति मध्ये किमपि मया विशेषेण यथा स्थापितः तथा अत्र फोर्स अस्ति, अधः गच्छति, इतः उपरि प्रभावः, अनयोः उपरि अधः प्रभावः अस्ति। एवमेव अन्ये उपरि अधः अपि प्रभावः मया स्थापितः,
वामे दक्षिणे अपि प्रभावः स्थापितः। ऊर्ध्वपि। यावत् वामे दक्षिणे ऊर्ध्व अधः प्रभावः मया स्थापितः, तेनैव मध्ये चतुर्षु दिक्षु प्रभावः अस्ति। कुत्रापि प्रभावः न्यूनं नास्ति। यदि कुत्रापि प्रभावः न्यूनं भवेत् तदा एतस्य मूर्तेः साक्षात् भूमौ पतनं भवितुमर्हति। तदा सः तं मूर्तिमपि नीत्वा गच्छति। दुष्टः खलः मुगलः तर्हि तं मूर्तिं स्वीकृत्य अपि सः गतवान्। तर्हि अत्र रहस्यं किं? प्रभावः। प्रभाव है भैया, प्रभाव से सारी दुनिया चलती है। जिसका प्रभाव है उसको सब नमस्कार करते हैं, जिसका प्रभाव नहीं उसको कोई पूछता नहीं। अत्र प्रभावस्य विशेषता। ये यदि प्रभावस्य इच्छा वर्तते चेत् तदा सूर्य सिद्धान्तस्य अध्ययनं कुरु, सूर्य सिद्धान्तस्य श्रवणं कुरु, सूर्य सिद्धान्तं प्रति निष्ठां कुरु, भगवत सूर्यस्य आराधनां कुरु। येषां सूर्य जन्म पत्रिकायां षष्ठे अष्टमे द्वादशे वा भवति, अर्थात नीचं गतः अस्ति चेत् तदा सूर्य संबंधित उपचारं भवेत्। सूर्यस्य स्थिति तत्र समीचीना न वर्तते जन्म पत्रिकायाम्, अतः तस्य आत्मायाः पवित्रीकरणाय तत्र सूर्यस्य उपासना कर्तव्या। अत्र पातः किं करोति? अरे पात का काम क्या है? पात का काम है भैया कि दक्षिण और उत्तर से उसको खींच के रखना। दक्षिण और उत्तर से उसको खींच के रखना। वह एक को दक्षिण से एक को उत्तर से खींच रहा है। तो दक्षिण उत्तर से जब खींच रहा है तो पूर्व वाला कहता है कि हमारे एरिया में आ गया तो प्रभाव। अत्र पातः, अत्र पश्यन्तु, अत्र पूर्वी पातः, अत्र पश्चिमी पातः, अत्र पूर्वी पातः। पातस्य प्रभावः, यत्र पातः पूर्वी पातः अस्ति ततः त्रिभा अंतरम, अधः अपि त्रिभा अंतरम पूर्वी पातस्य प्रभावः। ध्यान से सुनिए भाई इस बात को, तभी स्पष्ट होगा। ध्यानेन श्रोतव्यम मित्राणि। अत्र पूर्वी पातः, अत्र पश्चिमी पातः। पूर्वी पातः किं करोति? अरे पूर्वी पात का काम क्या है? तर्हि यदि पूर्वी पातात् षड त्रिभा अंतरे, यदि राहु यथा अस्ति ततः त्रिभा अंतरे यदि ग्रह स्यात् पूर्वी पातस्य त्रिराशि योजनेन त्रिराशि वियोजनेन, तीन राशि घटा दीजिए पात में से, वहां से लेकर पात तक और पात से लेकर तीन राशि जोड़ दिए वहां तक, अर्थात राहु इति ग्रह अस्ति तत्र ततः त्रिराशि वियोजनेन विशोधनेन यदमानम् अस्ति ततः आरभ्य राहु ग्रहे त्रिराशि योजनेन तावत् पर्यन्तम् यदि ग्रह स्यात् तदा तत्र प्रभाव अस्ति पूर्वी पातस्य, क्योंकि राहु की बाउंड्री में है। यदि पश्चिमी पातस्य पार्श्वे, पश्चिमी पातस्य पार्श्वे इत्युक्ते केतु तस्य त्रिभा अंतरे त्रिभा योजनेन वियोजनेन, यदि तयोः मध्ये यदि कश्चन अपि ग्रह स्यात्, कश्चन अपि ग्रह इत्युक्ते पातः चंद्रविमंडल सूर्यविमंडलयोः पातः राहु केतुश्च, केतु चंद्रमेव प्रभावयति न तो अन्येषां ग्रहाणाम्। अरे भैया आपकी पत्नी ही आपको डांटेगी, दूसरे की पत्नी नहीं डांट सकती। वो प्रभावित कर सकती है, मोहित कर सकती है आपको, परंतु डांट नहीं सकती। तत्र कारणं वर्तते पातः पूर्वी पातः यः अस्ति, पूर्वी पातः राहु यः अस्ति सः राहु चंद्रं प्रभावयति। चंद्रः उत्तरे भवति वा दक्षिणे, तत्र कारणं पातस्य एव, पातवशात् एव चन्द्रस्य दक्षिणोत्तरागतिः भवति। तर्हि पातवशात् एव दक्षिणोत्तरागति, अरे पात ही है जो दक्षिण और उत्तर की ओर भेजेगा। तर्हि पातः दक्षिणोत्तरे प्रेषयति, पातस्य कार्यम् अस्ति दक्षिणोत्तरे गमनं भवेत्। परन्तु अत्र ग्रहाणां स्पष्टीकरण प्रक्रियायां तत्र वृद्धि गतौ वृद्धि अस्ति, ह्रासः अस्ति इत्यस्य गणना तु ह्रासः अस्ति कुत्र गति, कस्यां गतौ ह्रासः, वृद्धि अस्ति कस्यां गतौ ह्रासः,
ग्रहाणां प्रागतित्वम् अस्ति। अतः गति या वर्तते ग्रहाणां सूर्यादारभ्य शनिं पर्यन्तं सप्तग्रहाणां प्रागतित्वं यथा अस्ति, तत्र गतिषु यः ह्रासः वृद्धिश्च भवति, तत्र कारणमस्ति पातः, शीघ्रोच्च मन्दोच्च पातः। शीघ्रोच्च मन्दोच्च नामक स्थानं पातश्च। पातः किं करोति? पूर्वस्यां गमनं ग्रहाणां भवेत् तद निर्धारयति। परन्तु पूर्वस्यां दिशि ग्रहाणां गमने विशेष प्रभावः अस्ति पातस्य। तेन किं जायते? ग्रहाणां गतौ न्यूनता आयाति। अरे भैया, जब बिल्कुल सीधा नहीं जाएगा तो गति तो न्यून हो ही जाएगी। यदि गति न्यूना भवितुमर्हति, तत्र कारणं किं? तत्र कारणं वर्तते गति न्यूना अस्ति। गति न्यूना अस्ति। यदि न्यूना अस्ति चेत् तदा मन्दगतिकाः, यदि शीघ्रः अस्ति चेत् तदा शीघ्रगतिकाः। कहीं गति तेज होगी तो कहीं धीरे भी हो। पाते अब देखिए, कहाँ तेज होगी कहाँ धीरे होगी। उत्तर ह्रास, उत्तर वृद्धि, अत्र ग्रह, अत्र पूर्वस्यां दिशि अनुमीयते, अत्र पश्चिमायां दिशि, अत्र पूर्वी पातः, अत्र पश्चिमी पातः। इतः ग्रह एवं गच्छति वा एवं गच्छति। अब ये बताइए, ग्रह ऐसे चला कि ऐसे? आपकी तरफ चल रहा है कि मेरी तरफ? हाँ जी, माधवन महोदय है। ग्रह अहम अत्र अस्मि। Eastern साधु। side, eastern side. हाँ, तर्हि अत्र अत्र भ्रमति, अत्र पूर्वस्यां दिशि, अत्र इतः अत्र गच्छति, प्राक्तः पश्चिमायां न गच्छति, परंतु दिश्यते दिश्यते तथैव। अरे दिखता ऐसा ही है कि पूर्व से पश्चिम की ओर जा रहा है, लेकिन जाता है पश्चिम से पूर्व की ओर ही। पूर्व के। हाँ, केवल नक्षत्र पीछे रह जाते हैं, ग्रह तो आगे ही दौड़ लगाता है। तदा अत्र मेष राशि, हाँ जी पश्यन्तु, अत्र मेष राशि, तदा वृष राशि उपरि अस्ति वा अधः? हाँ जी सुधीश महोदय। अधः महोदय। हाँ साधु, समीचीनं। तर्हि अधः अस्ति, यतो हि राशीनाम् उदयं भवति। अत्र मेष वृष मिथुन कर्क, अत्र यदा मेष वृष मिथुन कर्क, अत्र मेष वृष मिथुन कर्क, मेष राशेः उदयं पूर्वक्षितिजे, तदा वृष राशौ राशेः उदयः, मिथुन राशेः उदयः, एवमेव क्रमेण राशीनाम् उदयानि भवन्ति। अतः राशयः एवम् अस्ति। तर्हि इतः राशयः उपरि आगच्छति, उपरि आगच्छति। राशयः उपरि आगच्छति इत्युक्ते नक्षत्राणि अपि उपरि आगच्छति, परन्तु ग्रहाः पूर्वस्यां दिशि गच्छन्ति। अतः ग्रहाः नक्षत्रान् विहाय, राशीन् विहाय अग्रे गच्छति। अरे भाई, अश्विनी को छोड़कर भरनी पे जाएगा, ये सिस्टम बना दिया है। इसलिए दंत कथा प्रचलति। चंद्रः, चंद्रस्य पत्नी वर्तते सप्तविंशति। यदा अद्य अश्विनी नक्षत्रस्य पार्श्वे सप्तविंशति नक्षत्राणि वा अष्टाविंशति नक्षत्राणि यानि भवन्ति, तानि सर्वाणि एक दक्ष प्रजापति तेषां पुत्री वर्तते। अरे भैया, पुत्री है, चंद्रमा का 27 से शादी हुई, 28 से शादी हुई, रोज एक के पास जाएगा क्या? तो सूर्य कहाँ जाता है? तो वही पत्नी उनकी भी होगी। ये तो सिस्टम गड़बड़ा जाएगा। तो पत्नी भैया ठीक है, उसके प्रति, समझाने वाले के प्रति कृतज्ञता है, क्योंकि हमें रहस्य समझाया कि एक को छोड़कर आगे जाएगा। यदि अश्विनीं त्यज्य अग्रे भरणी नक्षत्रे गच्छति, परंतु अश्विनी नक्षत्रं त्यक्त्वा भरणी नक्षत्रे, भरणीं त्यक्त्वा कृत्तिकायां, कृत्तिका त्यक्त्वा कृत्तिका नक्षत्रं त्यक्त्वा रोहिणी नक्षत्रे, एवमेव क्रमेण ग्रहा नक्षत्रान् विहाय क्रमशः नक्षत्रेषु संचरन्ति। मेषं विहाय वृषराशौ, मेषं विहाय मिथुनराशौ, एवमेव क्रमेण ग्रहा नक्षत्रेषु राशिषु वा संचरन्ति। वस्तुतः ग्रहा न तु नक्षत्रेषु न राशिषु संचरन्ति। ग्रहा स्वस्वकक्षायां, सूर्यस्य कक्षा क्रांतिवृत्तं,
चंद्रादिग्रहाणां कक्षा स्वस्वविमंडलम। अतः स्वस्वविमंडलानि यानि भवन्ति, स्वस्वविमंडलानि यानि भवन्ति तत्रैव ग्रहाणां भ्रमणं भवति। सूर्यः यत्र भ्रमति तत्रैव क्रांतिवृत्तं, क्रांतिवृत्ते सूर्यस्य भ्रमणं, क्रांतिवृत्ते सूर्यस्य भ्रमणं, चंद्रादिग्रहाणां स्वस्वविमंडले भ्रमणमस्ति। अतः तत्र क्रांतिवृत्तद्वारा चंद्रादि ग्रहाणां विमंडल द्वारा तस्य ज्ञानं सम्यक् ज्ञानं भवितुमर्हति। परन्तु पातः, चन्द्रस्य पातः राहुकेतवश्च अस्ति। पूर्वस्यां दिशि पूर्वीपातः, पश्चिमायां दिशि पश्चिमपातः, तद्वत् अन्येषां ग्रहाणामपि पातः अस्ति। पातः नाम भौमस्य पातः। भौमस्य पातस्य ज्ञानाय क्रांतिवृत्तस्य ज्ञानं भवेत्, भौम विमंडलस्य ज्ञानं भवेत्। अनयोः विमंडलयोः पूर्वीपात पश्चिमीपात। एक बात हमेशा ध्यान दे लीजिए, पात स्थान की संज्ञा है, स्थानस्य संज्ञा वर्तते पातः, न तो पिंडस्य। अब आप पिंड को देखने लगोगे, राहु कहाँ है केतु कहाँ है, तो दिखेगा ही नहीं, पिंड थोड़ी ना है वो तो दो स्थानों का मिलन है। अब वो भी मिलन कैसे है, देखिए ध्यान से देखिए। बिंदु है, हाँ बिंदु है। खंडन बिंदु। अत्र सूर्य भ्रमति अस्मिन् वृत्ते चंद्रः, इसीलिए ये श्वेत है और ये लाल है, ध्यान दीजिए। ये रक्त है और ये श्वेत है। अब दोनों का ये मेलन हुआ, दोनों का मेलन हुआ, पूर्व में और पश्चिम में भी मेलन हुआ। परंतु अब ध्यान दीजिए, अत्र पश्यन्तु माधवन महोदय है, पश्यन्तु अत्र किमस्ति, अत्र सूर्य यस्मिन् वृत्ते भ्रमति तस्य नाम क्रांतिवृत्तं, चंद्र यस्मिन् वृत्ते भ्रमति चंद्रविमंडलम्। अत्र अनयोः वृत्तयोः मेलनं, चंद्रविमंडल क्रांतिवृत्तयोः मेलनम् अत्र अस्ति। एवं दृश्यते। तर्हि एतद् संपात स्थानं तर्हि नित्य अधा गच्छति नाम अत्र मेष वृष मिथुन अत्र अस्ति, निरंतर ऊपरी गच्छति, ऊपरी। अरे भाई, वृष के बाद मेष पे जाएगा, भरणी के बाद अश्विनी पे जाएगा पात। ग्रहा अग्रे गच्छन्ति, पातः पृष्ठे गच्छन्ति, अत्र मेलनम अस्ति। परंतु तयोः मध्ये देखो कितना डिफरेंस है दोनों के वृत्तों में। परंतु चक्षुभ्याम किं दृश्यते, अरे चंद्रस्य कक्षा समीपतमा कक्षा, भूमेः समीपतमा कक्षा चंद्रस्य, ततः बहु दूरं वर्तते सूर्यस्य कक्षा। अनयोः कक्षयोः मध्ये संपाता कदापि भवितुं नार्हति। अरे यदि सही मायने में देखा जाए, दोनों मिल ही नहीं सकते, दूर दूर तक की दूरी है, देखिए इतनी दूरी है, परंतु मिल गए। यदि 3D इत्यस्य 3D इति कॉन्सेप्टस्य यत्र निष्पत्ति जाता तत्र भवति सूर्य सिद्धान्ते एव। सूर्य सिद्धान्ते एव तस्य ज्ञानं भवितुमर्हति। अन्यत् कुत्रापि ततः प्राक् कुत्रापि 3 डायमेंशन इत्यस्य ज्ञानं कुत्रापि न भवति। ग्रहाणां 3 डायमेंशन या गति वर्तते, स्थिति वर्तते। 3 डायमेंशन नाम ऊर्ध्व अधान्तरम्, ऊर्ध्वाधरान्तरम्। एकवारं सर्वे मिलित्वा वदन्तु, अनम्यूट कुर्वन्तु, अनम्यूट कर लीजिए सभी। तीनों प्रकार का स्टैंडर्ड आपको समझ में आएगा। तीनों इधर वाले अपना म्यूट ही रखेंगे क्योंकि हमारे से ही आवाज आ जाएगी। ऊर्ध्वाधरांतर, ऊर्ध्वस्य अधः अनयोः अंतरम्, ऊर्ध्वाधर अंतरम्, ऊर्ध्वाधरांतरम्, ऊर्ध्वाधरांतरम्, दक्षिणोत्तरांतरम्, दक्षिणोत्तरांतरम्, पूर्वापरांतरम्, पूर्वापरांतरम्, दक्षिणोत्तरांतरम्, ऊर्ध्वाधरांतरम्। 3 types of difference between the all planets position.
सभी प्लैनेट्स में, सभी ग्रहों में जो अंतर है वो तीन प्रकार का है। ऊर्ध्व और अधः का, पूर्व और पश्चिम का, उत्तर और दक्षिण का। जहां पर दो अंतर का अभाव हुआ, ऊर्ध्वाधः, अरे ऊपर और नीचे में कोई अंतर नहीं हो सकता। अंतर रहेगा ही, उन दोनों में अंतर का अभाव कभी नहीं होगा। ऊर्ध्व में, ऊर्ध्व से कक्षा, कस्य कक्षा, सूर्य सूर्य से, अधः चंद्रस्य चंद्र छंदस्य से कक्षा। ऊर्ध्वी, ऊर्ध्व सूर्यस्य, अधः कक्षा वर्तते चन्द्रस्य। अन्यो मध्ये यावत् अन्तरं भवति तावदेव अन्तरं सर्वदा भवति, सर्वत्रैव भवति। न तु केवल यत्र मेलनम् अस्ति तत्रपि तावदेव अन्तरं, परन्तु पूर्वस्यां दिशि यत्र मेलनम् अस्ति वृत्तयोः, वस्तुतः मेलनं नास्ति, परन्तु चक्षुभ्यां यद् दृश्यते तत्र पश्यन्तु एवमस्ति। अत्र मेलनम्, अन्यो मध्ये तावदन्तरं पश्यन्तु, तद्वत् अन्तरमस्ति। परन्तु तद् अन्तरं, तद् स्थानं यत्र अनयोः मेलनमस्ति तद् स्थानं नित्यः प्रवहमानमस्ति पश्चिमायां दिशि। पातानाम्, अत्र पातानां पश्चिमागति इति उद्घोष्यते। तर्हि ग्रहाणां प्रागतित्वं पातानां, पातानां किं, पश्चिम दिशि पश्चिमागति। पश्चिम साधु माधव, माधव आचार्येण तत्र एनं प्रतिपादितम्। तद्वादौ एते वदन्ति, आचार्याः अपि वदन्ति, पातानां पश्चिमागति, पातानां पश्चिमागति, पश्चिमागति पातवशात् दक्षिणोत्तरागति। दक्षिणोत्तरागति पात्रवशात् पातवशात् दक्षिणोत्तरागति। दक्षिणोत्तरागति यदि पातानां पश्चिमा, पात पश्चिम की ओर जाएंगे, जी। ग्रहा पूर्वस्यां दिशि, ग्रहाणां गति पूर्वस्यां दिशि भवन्ति, तत्र प्रभावः पूर्वस्यां दिशि गच्छन्ति। तत्तत् कारणमस्ति अस्ति पातः शीघ्रोच मंदोच नामक स्थानम, तत्तत् प्रभावयन्ति। तीनों फोर्स लगेगी वहां पर, एक से काम नहीं चलेगा। तत्र कारणं किम्? एकवारं शिमलायाम् एका आङ्ग्लभाषायाः अध्यापिका तत्र पाठितवती। सदा सः पृच्छति, तर्हि मैं शिमला गया, अहं शिमला गतवान् इत्यस्य आङ्ग्लभाषायां कः प्रयोगः अस्ति? सा सा पृच्छति, सर्वान् छात्रान् सा पृच्छति, मैं शिमला गया, इसका इंग्लिश बनाओ। तर्हि अहं शिमलायां गतवान्, तर्हि तस्य आङ्ग्लभाषायां किमस्ति? तदा एकः बालकः वदति, महोदया अहम् एतस्य समाधानं दातुं न शक्यते, मया एतस्य समाधानं दातुं न शक्यते। तदा शिक्षिका पृच्छति, किमर्थम्? अहं न शिमलायां गतवान्, तदा किमर्थम् एतस्य समाधानं दातुं शक्यते? बालानां मानसिकी स्थिति पवित्रा। अरे भाई मैं गया ही नहीं, पवित्रता देखिए उस छात्र की, ये पवित्रता है, ये मूर्खता नहीं है। बहुत लोग इसी तरह की मूर्खता, इसको मूर्खता कहा था। एल्बर्ट आइंस्टाइन महोदयानां माता या आसीत्, तेषां पार्श्वे विद्यालयस्य पत्रम् आगतं, भवतः पुत्रः महामूर्खः, भवतः पुत्रः महामूर्खः, एतस्य पाठनाय अस्माकं पार्श्वे शिक्षकः नास्ति, शिक्षिका नास्ति, एतादृशः मूर्खता वर्तते एतस्य। तर्हि एतस्य मूर्खतायाः निराकरणाय अस्माकं विद्यालयस्य पार्श्वे शिक्षकः नास्ति। तदा तेषाम् आल्बर्ट् आइंस्टीन् महोदयानां माता माता चक्षुभ्यां, माता नेत्रे अश्रु अश्रु आगच्छन्ति तत्र। तर्हि आल्बर्ट् आइंस्टीन् पृच्छति, माता तत्र पत्रे किं लिखितं? माता वदति, बेटा तर्हि विद्यालयस्य पार्श्वे योग्य शिक्षकः नास्ति,
अरे योग्यः शिक्षकः नास्ति, तमेव अत्र लिखितम्। अत्र भवत्सदृशः विद्वान् तत्र विद्यालय पार्श्वे अस्ति एव न। अतः भवान् सम्यक्तया पठतु, तर्हि भवतः कृते अहमेव पाठयामि वा अन्यत् कुत्रपि पाठयामि। तर्हि तेन किं जातं, तेन किं तस्य प्रभावः किं, तत्र ततः 20 वर्षेभ्यः पश्चात् आल्बर्ट् ऐन्स्टीन् महोदयानां हस्ते तद् पत्रमेव आगतं। सः पठति, अनुभवः श्रावयति च। तर्हि तत् मातायाः वैशिष्ट्यं, मातावत् शिक्षिका वर्तते, परन्तु शिक्षकाणां दायित्वं वर्तते येषां बुद्धि न्यूना दृश्यमाना भवति तेषां बुद्धि जड़ बुद्धि। अरे जड़ है भैया, जड़ में ही चेतना छिपी हुई है। उसको केवल, अहिल्या को केवल राम चाहिए, बस छू दीजिए प्रेम से, भाव से, तो अहिल्या में प्राण आ जाएगा। तत्र यदा शिक्षिका पृच्छति, अहम शिमला गतवान, शिमलायां गतवान वा अगच्छ, तदा एतस्य आङ्ग्लभाषायाः प्रयोगः, तदा छात्रः वदति अहं शिमलायां न गतवान्, तदा एतस्य आङ्ग्लभाषायां प्रयोगः कः भवति, तस्य समाधानं मया न उपस्थाप्यते। तदा शिक्षिका वदति पुनः, अरे तस्य गमनाय आवश्यकता नास्ति। गमनाय प्रयोगः मा भवतु भो, केवल आङ्ग्लभाषायां प्रयोगः कः अस्ति तदेव कर्तव्यम्। तदा सः वदति, पुनः सः वदति, I want to Shimla. I want to Shimla. present tense, past tense and all. शिक्षिका पृच्छति, अरे बेटा किमर्थम, तीनों फॉर्म लगा दी, तीनों फॉर्म लगा दी। तदा छात्रः वदति, तर्हि तत्र उच्चः वर्तते, स्थानं तु बहु उच्चः वर्तते, एक में कैसे काम चलेगा मैडम जी, तीनों लगाना ही पड़ेगा, तीनों फॉर्म। गो से अकेला, गो में पर्याप्तं नास्ति, वंट अपि पर्याप्तं नास्ति, कोन अपि पर्याप्तं नहीं, त्रयाणां प्रयोगः तत्र भवति। अनेनैव प्रकारेण अत्र शीघ्रोच्च मन्दोच्च मंदोच्च पातः, पाता शीघ्रोच्चस्य प्रभावः अपि, पातस्य मंदोच्च प्रभावः अपि, मंदोच्च मन्दोच्चस्य अपि प्रभावः, एतेषां त्रयाणां प्रभावः तत्र भवत्येव। तेनैव सम्यक्तया ग्रहाणां गतेः प्रकल्पः तत्र अस्माभिः ज्ञायते। अत्र अधुना अग्रे चलामः। ये विषयाः अत्र मया अद्य प्रतिपादिताः, तेषां प्रासङ्गिकता उपयोगिता च सर्वत्रैव भवति। अतः तेषां मध्ये मध्ये आचमनीयं समर्पयामि, यथा देवानां कृते दीयते तद्वतेव अत्र पुनः पुनः पुण्येन तेषां विषयाणाम् आलोडनं भवेत्, तेनैव बुद्धौ तेषां स्थितिः सम्यक्तया भवितुमर्हति इति ध्येया मया पुनः एते विषयाः उपस्थापिताः। किञ्चित् प्रयोगेन, प्रयोगद्वारा एव सिद्धिः भवति, तस्य प्रयोग सर्वदा कर्तव्यं, निरन्तर कर्तव्यम् इति मम वचनस्य अभिप्रायः। अत्र पश्यन्तु, इतोपि चित्रं स्वीकृत्य
अत्र पश्यन्तु, अत्र वृत्तद्वयं मया स्थापितं। वृत्तद्वयम्, अत्र एकं वृत्तम्, अपरश्च द्वितीयवृत्तम्। अत्र एकं वृत्तं यद् वर्तते तस्य नाम भवति प्रतिवृत्तं। प्रतिवृत्तम् अपि द्विधा, मन्दप्रतिवृत्तं, शीघ्रप्रतिवृत्तम्। अत्र अङ्कद्वयं लिखितं, तस्य वृत्तस्य नाम भवति क्रान्तिवृत्तं। क्रान्तिवृत्ते एव ग्रहाणां गणना अस्माभिः क्रियते। वृत्तसूर्यसिद्धान्ते ग्रहाणां गति वस्तुतः तु स्वस्वकक्षायामेव, परन्तु तेषां गणना अत्र क्रान्तिवृत्ते एव अस्माभिः क्रियते। अतः केचन संस्काराः अपेक्षिताः वर्तन्ते तत्र, यतोहि प्रतिवृत्ते वास्तविक स्थिति, क्रान्तिवृत्ते अवास्तविक स्थिति भूत्वापि तस्य आधारेण वास्तविक स्थितेः ज्ञानं भवितुमर्हति। अत्र पश्यन्तु, प्रथमं वृत्तं भवति, तस्य नाम भवति प्रतिवृत्तं। द्वितीयं वृत्तं नाम भवति, अत्र केन्द्रं वर्तते, अत्रापि केन्द्रम्। उपरि यद् केन्द्रं वर्तते तद् केन्द्रं भवति प्रथमवृत्तस्य केन्द्रम्। अधः यद् केन्द्रम् अस्ति तद् द्वितीयवृत्तस्य केन्द्रम्। प्रथमं वृत्तं वर्तते प्रतिवृत्तं। प्रतिवृत्तस्य केन्द्रं भवति केन्द्रमेव वा प्रतिवृत्तकेन्द्रम् अपि वक्तुं शक्यते। द्वितीय क्रान्तिवृत्तस्य केन्द्रं भवति क्रान्तिवृत्तस्य केन्द्रं वा भूकेन्द्रम्, यतोहि भूसापेक्षमेव, भूमेः सापेक्षमेव क्रान्तिवृत्तस्य निर्माणम् अत्र अस्माभिः कृतं। तस्य क्रान्तिवृत्तस्य आधारेण एव तस्य केन्द्रस्य ज्ञानं, केन्द्रस्य आधारेण एव क्रान्तिवृत्तस्य ज्ञानं भवितुमर्हति। अतः भूकेन्द्रम् अत्र लिख्यते। भूके उपरि के लिख्यते के। अत्र अनयोः मध्ये अन्तरमस्ति, अनयोः मध्ये अन्तरमस्ति। अनयोः मध्ये नाम, अनयोः मध्ये अन्तरं यावत् परम् अन्तरम् अस्ति, यदि मन्दप्रतिवृत्तं स्वीकुर्मः तदा मन्दप्रतिवृत्तस्य केन्द्रं क्रान्तिवृत्तस्य केन्द्रम्, अनयोः मध्ये अन्तरमस्ति, परमन्तरं। तस्य नाम भवति मन्दान्त्यफलज्या। मन्दान्त्यफलज्या। एवमेव यदि प्रथमं वृत्तं भवति शीघ्रप्रतिवृत्तं, द्वितीयवृत्तं भवति क्रान्तिवृत्तं, तदा तयोः अन्तरमस्ति, तद् अन्तरं वर्तते शीघ्रान्त्यफलज्या। एकवारं वदतु। प्रतिवृत्ते उच्यतां। प्रतिवृत्ते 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 प्रतिवृत्तकेन्द्रं प्रतिवृत्तकेन्द्रं केन्द्रं भूकेन्द्रं भूकेन्द्रं अन्योः केन्द्रयोः अन्तरं तयोः केन्द्रयोः अन्योः अन्तरं केन्द्रं अन्त्या भवति, अन्त्यफलज्या भवति। अन्त्यफलज्या भवति। अन्त्यफलज्या। तर्हि अन्त्यफलज्या यदि मन्दप्रतिवृत्तस्य केन्द्रम् उच्यतां, मन्दप्रतिवृत्तस्य केन्द्रं मन्दप्रतिवृत्तस्य केन्द्रं क्रान्तिवृत्तस्य केन्द्रं क्रान्तिवृत्तस्य केन्द्रम् अनयोः अन्योः केन्द्रयोः केन्द्रयोः अन्तरं मन्दान्त्यफलज्या भवति। मन्दान्त्यफलज्या भवति। एवमेव शीघ्रप्रतिवृत्तस्य केन्द्रं शीघ्रप्रतिवृत्तस्य केन्द्रं क्रान्तिवृत्तस्य केन्द्रं क्रान्तिवृत्तस्य केन्द्रं वा भूमेः केन्द्रं भूकेन्द्रस्य भूकेन्द्रं तर्हि शीघ्रप्रतिवृत्तस्य केन्द्रं भूकेन्द्रं
उच्यताम शीघ्र प्रतिवृत्तस्य केन्द्रं शीघ्र प्रतिवृत्ति केन्द्रम क्रांतिवृत्तस्य केन्द्रम क्रांतवृत्तस्य केन्द्रम क्रान्तिवृत्तस्य केन्द्रम् अन्योः केन्द्रयोः अन्योः केन्द्रयोः केन्द्रयोः अंतरम नाम अंतरम अनन्तरं नाम नाम शीघ्रांत्य फलज्या शीघ्रांत फलज्या शीघ्रांत्य फलज्या नाम लार्जेस्ट डिफरेंस बिटवीन द द प्रतिवित्त केन्द्रम एंड भूकेन्द्रम अनयोः मध्ये परम अंतरम भवति एतावत् अंतरम वर्तते अयि भौमिस्थाने अत्र परम अंतरम भवति यदा यदा ग्रह ध्यानेन पश्यन्तु मित्राणि अत्र वर्तते ग्रहस्थान अत्रापि अस्ति ग्रहस्थानम् भूकेन्द्रवशात् दर्शनेन ग्रहस्य दर्शनम् अत्र अस्ति अधः परन्तु प्रतिवित् केन्द्रवशात् ग्रहस्य दर्शनम् उपरि अस्ति अनयोः मध्ये कियदन्तरं वर्तते एतावत् अन्तरम् अनयोः मध्ये भूकेन्द्रद्वारा अत्र इतः प्रतिवित् केन्द्रद्वारा अत्र ग्रहस्य दर्शनम् अस्ति भूकेन्द्रद्वारा अत्र ग्रहस्य दर्शनमस्ति तदा तयोः मध्ये परमन्तरमस्ति एतावत् अन्तरं परमस्ति यथा अत्र अन्तरमस्ति तावदेव अन्तरमस्ति अत्र तेन किं भवति मन्दान्त्यफलज्या अत्र भवति वस्तुतः ग्रहा वृत्तेन भ्रमन्ति ग्रहा तु ग्रहा भ्रमन्ति दीर्घवृत्ते ग्रहा कुत्र भ्रमन्ति दीर्घवृत्ते दीर्घवृत्ते परन्तु तेषां गणना अत्र वृत्ते अस्माभिः क्रियते अतः तेनेव कारणेन संस्काराः अपेक्षिताः भवन्ति इसीलिए संस्कारों की जरूरत है भाई नहीं तो संस्कारों की जरूरत ही नहीं थी संस्कार करने क्यों हैं संस्कार करने इसीलिए हैं क्योंकि क्रांतिवृत्त में ग्रह नहीं घूमते वृत्त में ग्रह नहीं घूमते फिर भी हम कह रहे हैं कि वृत्त में घूम रहा क्रांति जबरदस्ती थोप रहे हैं जब थोप रहे हैं तो कुछ संस्कार हमको करने पड़ेंगे क्योंकि ग्रहा तत्र भ्रमन्ति स्वस्वकक्षायां ग्रहा दीर्घवृत्ते भ्रमन्ति परन्तु तेषां गणना क्रान्तिवृत्ते अस्माभिः क्रियते तेनैव संस्काराः अपेक्षिताः सन्ति अन्यथा संस्काराणाम् आवश्यकता एव नास्ति परन्तु अत्र सूर्यसिद्धान्त आधारीकृत्य अस्माभिः पठ्यते अतः संस्काराः के भवन्ति तेषां ज्ञानं सम्यक्तया भवेदेव इति अभिप्रायम् अत्र यदि अत्र ग्रहस्थानमस्ति अत्र अपि अस्ति भूकेन्द्रात् अपि अत्र ग्रहस्थानं यतोहि भूकेन्द्रात् क्रान्तिवृत्तेव ग्रहस्य दर्शनं परन्तु प्रतिवित्तात् अत्र एतावत् पर्यन्तम् अन्तरमस्ति तदा तयोः स्थितिः एकस्मिन् एव बिन्दौ अर्थात यदि ऊ नामक स्थाने यदि केन्द्रात् नाम प्रतिवित्तस्य केन्द्रात् प्रतिवित्तस्य सर्वाधिक उच्चतम स्थाने गच्छति रेखा सूत्रं तदा यत्र तद् सूत्रं स्पर्शति एवमेव क्रान्तिवृत्तस्य केन्द्रात् यत्र वर्तते क्रान्तिवृत्ते ग्रहस्थानं तयोः ग्रहस्थानयोः यद् अन्तरं वर्तते तद् अन्तरं शून्यं किमर्थं शून्यं यत्र अस्ति दर्शनं यस्मिन् राश्यांश कला विकलायां यस्य अन्तरं यस्य दर्शनं भवति तत्रैव अन्येषां ग्रहाणामपि कर्तव्यं यत्र भौमः इति मन्ये अधः अपि भौमः उपरि अपि भौमः तु एकस्मिन् वृत्ते एव भ्रमितुं शक्यते तर्हि प्रतिवृत्ते वास्तविक भौमस्य स्थानं परन्तु गणना क्रान्तिवृत्ते क्रियते तदा अनयोः मध्ये अन्तरं वस्तुतः दृश्यते परन्तु
भूकेन्द्र केन्द्रस्य दर्शनेन तयोः मध्ये अंतरम न दृश्यते। दोनों में अंतर नहीं है भैया, क्रांति वित्तीय ग्रह और प्रतिवित्तीय ग्रह, अनयोः मध्ये अंतरम न दृश्यते। अतः तत्र ग्रहाणां मध्यमा गति भवति। ग्रह एवरेज स्पीड से यदा यदा ग्रहस्य गणित आधारेण अस्माभिः यद् ग्रह स्पष्टीकरण प्रक्रियायां मध्यम ग्रह अस्माभिः साधितः, आहार गण के अनुपात से हमने मध्यम ग्रह निकाल लिया। अब वह मध्यम ग्रह यदि उच्च के तुल्य हो जाए, उसी ग्रह के उच्च के तुल्य हो जाए, तो फिर क्या हो जाएगा, तब ये समझ लीजिए वह ग्रह मध्यम गति से ही चल रहा है। स ग्रह मध्यम गति का तदा फलस्य अभावः। ध्यान दीजिए भैया, परम फल कहाँ होगा ये हमको पता चल गया, और फल कहाँ नहीं होगा ये भी हमको पता चलना चाहिए। यदि फल कहाँ होगा ये पता चल गया और फल कहाँ नहीं है ये नहीं पता चला तो गड़बड़ा जाएगा। अतः परम परम फलज्या, परम फलज्या नाम शीघ्रांत्य फलज्या मंदांत्य फलज्या। शीघ्रांत्य मंदांत्य फलज्या यत्र वर्तते तावद एव अंतरम भवति। परम अंतरम मंद प्रतिवित्ते मंद फलम मंद परम फलम, शीघ्र प्रतिवित्ते शीघ्र परम मंद फलम। परंतु यदि ग्रह क्रांतिवित्तीय ग्रह प्रतिवित्तीय ग्रह, प्रतिवित्तीय नाम मंद प्रतिवित्तीय ग्रह, मंद प्रतिवित्तीय ग्रह क्रांतिवित्तीय ग्रह, अनयोः ग्रहयोः ऐक्यता भवति, तदा संस्काराः तत्र नापेक्षिताः, तत्र मध्यम ग्रह एव स्पष्ट ग्रह भवति। अरे अब जरूरत नहीं है, आप तो पा गए हो भैया, मंदिर में आ गए हो, अब भगवान का दर्शन पा जाओगे। ये तत्र संस्काराः नापेक्षिता, अतः यत्र संस्काराः नापेक्षिता तस्य ज्ञानम अपि भवेत्। भगवान श्री कृष्ण को क्या संस्कार चाहिए, परंतु गए सांदीपनी ऋषि के आश्रम में गए और शिक्षा ग्रहण की। अब उनको संस्कार, सुदामा जी त्रिकाल वेता थे जन्मजात, उनको शिक्षा की आवश्यकता नहीं, परंतु वहां पर गए तेषां कृते गुरूणाम उपदेशः गुरूणाम आज्ञा तरी सर्वकरी आसीत्। अत्रापि तद्वदेव यत्र भूकेन्द्रात् दर्शनेन क्रांतिवित्त केन्द्रात् दर्शनेन प्रतिवित्त केन्द्रात् दर्शनेन ग्रहाणां स्थिति यदि ऊ नामक स्थाने उच्चे भवति चेत तदा तयोः मध्ये क्रांतिवित्तीय ग्रह मंद प्रतिवित्तीय वा शीघ्र प्रतिवित्तीय ग्रह तयोः मध्ये अंतरम नास्ति। तेन अंतराभावः अस्ति चेत तदा तदा मंद फलस्य शीघ्र फलस्य अभावः तत्र भवति। अरे भैया, संस्कारी आदमी को क्या जरूरत है संस्कार की। सैव मध्यम ग्रह संस्कृत स्पष्ट ग्रह भवति तत्र इति अस्माकं मम वचनस्य अभिप्रायः। परंतु अत्र पश्यन्तु, अत्र मया वृत्तस्य निर्माणं विहितम्। एतस्य केन्द्रं कुत्र अस्ति, एतस्य परिमाप कियद् वर्तते। अत्र पश्यन्तु, यावत् परम अंतरम् अत्र अस्ति, यावत् परम अंतरम् अस्ति तावद् अंतरेण इतः एकं वृत्तस्य निर्माणं क्रियते। तं वृत्तं भवति मंद नीचोच वृत्तम्। मंद नीचोच वृत्तस्य या परिधि वर्तते सा परिधि वर्तते मंद नीचोच परिधि। मंद परिध्यंशाः। एवमेव यदि एतद् वृत्तं वर्तते शीघ्र प्रतिवृत्तं, तदा एतद् वृत्तं भवति ऊचोच नीचोच वृत्तम्। एतद् नीचोच वृत्तस्य आधारः भवति शीघ्रफलम्। शीघ्रफलस्य या परम अंतरं भवति तद एव भवति शीघ्र परिधंसाः। अतः शीघ्र परिधंसानां ज्ञानं भवेदेव, तेन एव तस्य सम्यक् ज्ञानं भवितुम् इतः एवं
एवं परिधि निर्माणं भवति। केन्द्रात् यावतंद्रम परिधि पर्यंतम भवति तावदेव भवति परिध्यंश। अरे भाई, परिधि के अंश जो बताए थे वो अंश कम होंगे कि ज्यादा होंगे, इसी चित्र के द्वारा ज्ञान होगा। यदि इस चित्र की सहायता हम नहीं लेंगे तो इसका ज्ञान नहीं हो सकता। अनेनैव एतस्य सम्यक् ज्ञानाय सम्यक् उपस्थापनाय च शीघ्र परिध्यंशानां मंद परिध्यंशानां ज्ञानं कथं भवेत् तस्य समाधानम् अस्ति। पुनः एकवारं, यत्र भूकेन्द्रात् ग्रह दर्शनेन के नामक प्रतिवित् केन्द्रात् यदि ग्रहस्य दर्शनम् अस्ति तदा तयोः दर्शनेन ग्रहस्य स्थानं यदि पृथक् पृथक् स्यात् तदा परम अंतरम भवति। अत्र मया यत्र नीलवर्णीय रेखा द्वारा मया उपस्थापितः। परंतु यदि यदि ग्रह उच्च स्थानं यत्र अस्ति तत्र प्रतिवित्ते यदि तत्रैव ग्रह स्थानं उ डैश यत्र मया लिखितः, यदि तत्र अपि ग्रह स्थानम् अस्ति चेत् क्रांतिवित्ते गणना योग्य तो क्रांतिवित्ते एव ग्रह स्थानम् अस्ति। तेन किं ज्ञायते, तेन अस्माभिः ज्ञायते यत् पश्यन्तु तदा तयोः मध्ये ऐक्यता। यतो हि यस्मिन् राश्यंश कलाविकलायां प्रतिवित्तीय ग्रह तस्मिन्नेव राश्यंश कलाविकलायां क्रांतिवित्तीय ग्रह भवति, तदा तयोः मध्ये अन्तरं नास्ति। तेनैव अन्तरस्य अभावः। यदि अन्तरस्य अभावः अस्ति तदा ते ग्रहा एव स्पष्टतां याति इति उद्घोष्यते अत्र। एतस्य सम्यक् ज्ञानाय प्रतिवित्तस्य निर्माणमपि भवेत्, क्रान्तिवृत्तस्य निर्माणमपि भवेत्, क्रान्तिवृत्तस्य निर्माणमपि भवेत्, प्रतिवित्तस्य निर्माणमपि भवेत्। तेनैव एतस्य सम्यक् ज्ञानं भवितुम् अर्हति। अतः गणितद्वारा एतस्य समाधानाय सर्वादौ प्रतिवित्तं ततः किंचित् अधः क्रांतिवृत्तस्य निर्माणं क्रियते। तदा ऊर्ध्वाधर रेखा यत्र स्थाप्यते, यत्र उ लिखितं ऊतः नी डैश पर्यन्तं रेखा स्थाप्यते। पुनः यत्र वृत्तस्य प्रथम वृत्तस्य केंद्रम अर्थात प्रतिवृत्तस्य केंद्रम स्थापितं तत्र एक क्षैतिज गता रेखा, अरे बाएं से दाएं की ओर एक रेखा लगा देंगे, ये देखिए। इसी तरह भूकेन्द्रात् अपि रेखा क्रियते, तयोः मध्ये परमंतरम, अत्रापि परमंतरम। तेन किं ज्ञायते, परम फलज्या। परम फलज्या नाम यदि प्रतिवित्तम मंद प्रतिवित्तम अस्ति तदा मंद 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 फलज्या, यदि शीघ्र प्रतिवित्तम अस्ति तदा शीघ्र फलज्या भवति। एतस्य फलज्यायाः परम ज्ञानेन परम संस्कारः कथं भवति तस्य ज्ञानं भवितुमर्हति। परंतु यदि ग्रह यदि उ डैश मध्ये अस्ति तदा तस्य ज्ञानं कथं भवेत्, तदा सा यह मध्यम ग्रह अस्माभिः गणित द्वारा साधितः सा एव ग्रह भवति, सा एव ग्रह भवति स्पष्ट ग्रह। तत्र अनेनैव चित्रेण एतस्य सम्यक् ज्ञानं भवितुमर्हति। बंध परिध्यंशाः शीघ्र परिध्यंशाः कथं भवन्ति तेषां समाधानम् अत्र उपस्थाप्यते। एतावत् पर्यन्तमेव शीघ्र परिध्यंशानां मंद परिध्यंशानां प्रयोजनं किं स्यात्, तेषां ज्ञानं यथा ग्रन्थे लिखितं तद् किं स्यात् तस्य समाधानम् अत्र अस्माभिः प्राप्तम्। अधुना तेषां संस्काराणां प्रयोगः कथं भवति तद्विषये किञ्चित् वक्तव्यं वर्तते। श्लोक संख्या 38 मध्ये यद् उद्बोधितं तद् पुनः एकवारं स्थाप्यामि। ओज युग्मान्तर्गुणा भुजज्या ओज नाम विषम वृत्तस्य चत्वारः पादा, प्रथम तृतीय पादः द्वितीय चतुर्थ पादाश्च। प्रथम तृतीय पादे च प्रथम तृतीय पादे च किं विशेषण स्यात्, प्रथम तृतीय पादे च विषम
पाद तस्य संज्ञा विषमपादः। विषमपादे समान संस्काराः भवन्ति। समपादे द्वितीय चतुर्थे च पादे समान संस्काराः तत्रपि भवन्ति। प्रथमे पादे यथा संस्काराः द्वितीय पादे ततः किञ्चित् पृथक् संस्काराः क्रियन्ते। एवमेव प्रथम पादे यथा संस्काराः क्रियन्ते तद्वत् एव तृतीय पादे संस्काराः। यथा द्वितीय पादे संस्काराः क्रियन्ते तद्वत् एव चतुर्थे पादे संस्काराः अस्माभिः करणीयाः। अतः प्रथम विषमपदान्तानाम् अत्र मानानि शीघ्र परिधेयमानं मंद परिधेयमानं यद् वर्तते तेषाम् उपस्थापनं हयस्तनदिने अस्माभिः श्रुतमेव। अतः यदि विषमपदान्तानां मन्दपरिध्यंशानां शीघ्रपरिध्यंशानां ज्ञानमस्ति, समपदान्तानामपि मन्दान्ते मन्दपरिधेः शीघ्रपरिध्यंशानां मन्दपरिध्यंशानां ज्ञानमस्ति, तदा किं क्रियते? तदा अनयोः अन्तरं क्रियते। अनयोः नाम ओज नाम विषम पदान्तस्य परिधि नाम परिधि द्विधा। परिधि अत्र द्विधा अस्मिन् प्रसंगे अस्मिन् परिधि द्विधा। द्विधा नाम मंद परिधि शीघ्र परिधि। मंद परिधि शीघ्र परिधि। मंद परिधौ मंद परिध्यंशाः, शीघ्र परिधौ शीघ्र परिध्यंशाः। अतः शीघ्रफलस्य आधारेण शीघ्र नीचोच वृत्तस्य निर्माणं, मंद परम मंद फलज्यायाः आधारेण तावदेव त्रिज्यायाः अनुपातेन तत्र मंद नीचोच वृत्तस्य निर्माणं भवति इति अनेनैव अस्माभिः ज्ञायते। अत्र योज युग्मान्तर ओज नाम विषमराशौ मंद परिध्यंशानां यजमानं, युग्म नाम सम पदान्ते मंद परिध्यंशानां यजमानम् अस्ति। तयोः अन्तरं क्रियते। तयोः विषमपादे मंद परिध्यंशा, समपादे मंद परिध्यंशाः, अनयोः अन्तरं क्रियते। अनयोः अन्तरेण किं प्राप्तम्? अनयोः अन्तरेण परम अन्तरं प्राप्तम्। यदा परम अन्तरं भवति तस्य अन्तरस्य गुणा भुजज्या क्रियते। भुजज्या नाम प्रथम पादे आजी आचार्याः रवि वामन महोदयाः आचार्याः तत्र भुजज्यायाः दर्शनं किम्? तस्य प्रथम पादे गतांशाः भुजांशाः भवन्ति, गम्यांशाः कोट्यंशाः। एवमेव तृतीय पादे गतांशाः भुजांशाः, भुजांशानां ज्या भुजज्या, गम्यांशानां ज्या कोटिज्या भवति। ततः विपरीतं भवति द्वितीय चतुर्थे च पादे। गतांशानां ज्या कोट्यंशाः, गतांशानां ज्या तत्र ओज्या वा कोटिज्या, गम्यांशानां ज्या भुजज्या भवति द्वितीय चतुर्थे च पादे। एवमेव अत्र भुजज्या यद् वर्तते, भुजज्यायाः गुणा क्रियते। केन गुणा? ओज युग्मान्तरेण गुणा क्रियते। तदा त्रिज्यमानेन विभज्यते। तदा यद् फलं भवति युग्मवृत्ते धननं स्यात्। यदि युग्मवृत्तम् अस्ति समपदान्ते यदि ग्रहस्य स्थानम् अस्ति तदा आदौ धनं तथा पश्चात् ऋणं क्रियते संस्काराय। एवमेव ओजात् यदि ओज पदान्ते यदि अर्थात विषम पदान्ते यदि तेषां स्थितिः अस्ति तदा ऊन अधिके, ऊन नाम आदौ विशोधनम तदनंतर योजनम क्रियते। पहले भैया ऐसा है यदि ग्रह युग्म वृत्त में हैं तो पहले घटाएंगे फिर जोड़ेंगे। अब क्या घटाएंगे जोड़ेंगे आगे बताएगा, आगे उसके लिए चिंता नहीं करना है। अब विषम में पहले घटाएंगे और फिर जोड़ेंगे। इस प्रकार से संस्कारों का अनुपालन करना है। अब गुरुजी के पास गया, बोला गुरुजी मैं आया हूँ। बोला किस लिए? बोला संस्कारी होने के लिए।
तो गुरुजी ने एक कहा कि अभी तुम 1 हफ्ता रुको, तुम्हें देखता हूं मैं। गुरुजी ने देखा कि यह तो 16 घंटे सोता है। गुरुजी ने देखा कि यह 2 घंटे पढ़ता है। गुरुजी ने अनेकों दिनचर्या के अनेकों कार्यों को देखा। फिर गुरुजी ने कहा, ऐसा है, यदि तुम संस्कारी होना चाहते हो, जो ये तुम 12-14 घंटे सोते हो, इसको लाओ 6 घंटे पे, क्योंकि विद्यार्थी को 6 घंटे दो कहते हैं। ब्रह्मचारिणां कृते प्रहारद्वयम्, द्वयम्। 2 प्रहर ही सोना है, तीसरे प्रहर नहीं सो सकते। उसके बाद ये समझ लीजिए राक्षस बन जाओगे। अब देखो राक्षस बनना है कि क्या बनना है, ये ब्रह्मचारियों के लिए कहा। गृहस्थानां कृते ततः किंचित न्यूनम न्यूनम न अधिकम कालम अपेक्षितम। और भी दायित्व है भाई, पति धर्म भी है, पिता धर्म भी है, और भी बहुत कार्य हैं। तत्र तेषां कृते अधिकः कालः दीयते, प्रायः 3 प्रहरात्मक कालः तेषां कृते दीयते। 8 घंटे दिया जाता है उनके लिए, गृहस्थियों के लिए 8 घंटे। परंतु ये संतति प्राप्य ये ब्रह्मचारिणः वर्तन्ते। अरे भाई संतान इत्यादि हो गई, अब तो दायित्व तो बदल गया ना। अब पति पत्नी का संबंध भाई बहन की तरह हो जाता है। यदा संतति प्राप्ता प्राप्ता तत्पश्चात भर्तृ भगिनी भर्तृ भार्यायाः भार्य संबंधः भगिनी भ्रातावत् एव भवति। तत्र इति शास्त्रादेशः, न तु मम वाणी, इति शास्त्रादेशः। तदा यदि तदैव यदि संबंधः क्रियते चेत तदा दोषाय भवति, न तु कल्याणाय। तब फिर संस्कारी संतान कुसंस्कारी संतान होगी तो फिर किसको दोष देंगे? तब फिर दोष मत दीजिएगा ज्योतिषी को। अतः केवल संस्कारी संतति भवेत्, तस्य प्राप्त्यर्थम इतस्ततः ब्रह्मचार्यस्य ब्रह्मचार्यस्य तर्हि इतस्ततः प्रक्षेपणं मा भवेत्, तर्हि संकल्पं भूत्वा ब्रह्मचार्यस्य पालनं भवेत् इति मया अत्र उद्घोष्यते। तेनैव वयं संस्कारिणः भवामः। गृहा तु संस्कारिणः कथं भवति तेषां विषये तु चर्चा प्रचलति एव। गृहा तु संस्कारिणः भविष्यन्ति एव, स्पष्टीकरणं ग्रहाणां तु भवन्ति एव। यतो हि भास्कराचार्येण एतस्मिन् विषये उच्यन्ते, यात्रा विवाहोत्सवजातकादौ केटैः स्फुटिरेव फलस्फुटत्वं स्यात् प्रोच्यते तेन नवश्चराणां स्फुटक्रियाधिगणितज्ञकिद्याम्। यात्रा विवाहोत्सवादि कर्मेषु भास्कराचार्येण सिद्धांत शिरोमणौ लिखितम्। स्पष्ट ग्रहा ये भवन्ति तेषाम् आधारेण एव स्पष्ट फलादेशः भवितुमर्हन्ति। अत्रैव विरम्यते। सहना भवतु सहनौ सहनौ भुनक्तु भुनक्तु सह सह वीर्यं वीर्यं करवावहै करवावहैः तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। श्वः मिलामः।